श्री सूर्य दिव्य कवच स्तोत्रम्। ओम अस्य श्री सूर्य नारायण दिव्य कवच स्तोत्र महामंत्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः। श्री सूर्य नारायणो देवता सोमबीजां यां शक्तिः यां कीलकां श्री सूर्य नारायण प्रसाद सिद्ध्यर्थे पाठे विनियोगः। ध्यानं त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वांगं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। क्षया पश्मारकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणा। एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरजीवी भविष्यति। श्री सूर्य स्तोत्रम्। ओम सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं। श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम्। एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। लोहितस्वर्णसङ्काशं सर्वलोकपितामहं। सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहम्। त्वं देव ईश्वरः शक्रा ब्रह्म विष्णुमहेश्वराट्। परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहम्। त्वं देवलोककर्ता च कीर्त्यात्मा करुणांशकं। तेजोरुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहम्। पृथिव्यप्तेजो वायुश्च चात्माप्याकाशमेव च। सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं। गगनालिङ्गमाराध्यं
त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि साङ्क्रान्त्यायुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाचपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। अग्रेश्वरसमोपेतु सोमनाथस्तथैव च कैदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यविनिर्मुक्तः सूर्यलोकं स गच्छति। श्रीसूर्यनारायणाय नमः। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायणशङ्करात्मन्। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं देवगणेषु पूजितं विप्रैः स्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यदृक्यजुःसामशोषं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यः मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं विश्वसृजं प्रसिद्धा मुत्पत्तिरक्षा प्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च
पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरिर्युगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षया पश्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणा एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरजीवी भविष्यति। श्रीसूर्यस्तोत्रम् ॐ सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्मविष्णुमहेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा करुणां सकं
तेजो रुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहम् पृथिव्यप्तेजो वायुश्च चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम् निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम् सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि साङ्क्रान्त्यायुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाचपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् ह्यग्रेश्वरसमोपेतु सोमनाथस्तथैव च कैदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यविनिर्मुक्तः सूर्यलोकं स गच्छति श्रीसूर्यनारायणाय नमः। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणेषु पूजितं विप्रैः स्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृक्यजुःसामशोषं प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यः मर्त्यलोके यत्कालकालाद्यमनादिरूपं
पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरिर्युगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणा एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरजीवी भविष्यति। श्रीसूर्यस्तोत्रम् ॐ सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं
सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं। त्वं देव ईश्वरः शक्र ब्रह्म विष्णु महेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं। त्वं देवलोककर्ता च कीर्त्यात्मा करुणांसकं तेजोरुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं। पृथिव्यप्तेजो वायुश्च चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहम्। निर्मलं निर्विकल्पं च निर्विकारं निरामयं जगत्कर्ता जगद्धर्तास्त्वां सूर्यं प्रणमाम्यहम्। सूर्यस्तोत्रं जपे नित्यं ग्रहपीडा विनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः। शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात्। एकादशी सहस्राणि साङ्क्रान्त्यायुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात्। अश्वमेधसहस्राणि वाचपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात्। गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात्। ह्यग्रेश्वरसमोपेतु सोमनाथस्तथैव च कैदारमुदकं पीत्वा पुनर्जन्म न विद्यते। सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यविनिर्मुक्तः सूर्यलोकं स गच्छति। श्रीसूर्यनारायणाय नमः। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन्। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं देवगणेषु पूजितं विप्रैः स्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं। यन्मण्डलं व्याधिविनाशदक्षं यदृक्यजुःसामशोषं प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं।
यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यः मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरिर्युगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते। त्रिमूर्तिरूपं विश्वेशं शूलमुद्गरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कुक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वांगं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिविवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणा एकभुक्तं व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरजीवी भविष्यति। श्री सूर्यस्तोत्रम्
ॐ सप्ताश्वं समारुह्य अरुणसारथिमुत्तमं श्वेतपद्मधरं देवं त्वां सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषणम् एकचक्रधरं देवं त्वां सूर्यं प्रणमाम्यहं लोहितस्वर्णसङ्काशं सर्वलोकपितामहं सर्वव्याधिहरं देवं त्वां सूर्यं प्रणमाम्यहं त्वं देव ईश्वरः शक्र ब्रह्मविष्णुमहेश्वराट् परं धर्मं परं ज्ञानं त्वां सूर्यं प्रणमाम्यहं त्वं देवलोककर्ता च कीर्त्यात्मा करुणांशकं तेजोरुद्रधरं देवं त्वां सूर्यं प्रणमाम्यहं पृथिव्यप्तेजो वायुश्च चात्माप्याकाशमेव च सर्वज्ञं श्रीजगन्नाथं त्वां सूर्यं प्रणमाम्यहम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं गगनालिङ्गमाराध्यं त्वां सूर्यं प्रणमाम्यहं निर्मलं निर्विकल्पं च निर्विकारं निरामयम् जगत्कर्ता जगद्धर्ता त्वां सूर्यं प्रणमाम्यहं सूर्यस्तोत्रं जपे नित्यं ग्रहपीडाविनाशनं धनं धान्यं मनोवाञ्छा श्रियः प्राप्नोति नित्यशः शिवरात्रिसहस्रेषु कृत्वा जागरणं भवेत् यत्फलं लभते सर्वं तद्वै सूर्यस्य दर्शनात् एकादशी सहस्राणि साङ्क्रान्त्यायुतमेव च सप्तकोटिषु दर्शेषु तत्फलं सूर्यदर्शनात् अश्वमेधसहस्राणि वाचपेयशतानि च कोटिकन्याप्रदानानि तत्फलं सूर्यदर्शनात् गयापिण्डः परं दाने पितॄणां च समुद्धरं दृष्ट्वा ह्यग्रेश्वरं देवं तत्फलं समवाप्नुयात् अग्रेश्वरसमोपेतु सोमनाथस्तथैव च कैदारमुदकं पीत्वा पुनर्जन्म न विद्यते सूर्यस्तोत्रं पठे नित्यमेकचित्तः समाहितः दुःखदारिद्र्यविनिर्मुक्तः सूर्यलोकं स गच्छति श्रीसूर्यनारायणाय नमः। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। यन्मण्डलं दीप्तकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं देवगणेषु पूजितं विप्रैः स्तुतं भावनमुक्तकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं गूढमतिप्रबोधं
धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं व्याधिविनाशदक्षं यदृक्यजुःसामशोषं प्रगीतं प्रकाशितं येन च भूर्भुवः स्वः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्याद्यः मर्त्यलोके यत्कालकालाद्यमनादिरूपं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विष्णुचातुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कालकल्पाक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धमुत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो रात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरिर्युगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धिसङ्गा यन्मण्डलं वेदविदः स्मरन्ति पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते।